चादाद्यानृगादयः सौकल्यं चादशर्याते एककुत्स्थस्य च धीमतः खड्वाङ्गस्य च मान्धातु सौमरे सकलस्य च रामस्य कौसलेन्द्रस्य चरितं किल्बिषापहं निमेरङ्गपरित्यागो जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य निःशत्रकरणम्बुवः कैलस्य सोमवंशस्य इरादेर्नौचस्य च दौशल्येर्भरतस्यापि चन्दनोस्तत्सुतस्य च इरादेर्जेष्ठपुत्रस्य योर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले तस्य कर्माण्यपाराणि कीर्तिदान्यसुरद्विषः भूतलासुमयःपानं झगडोच्चाटनं शिशोः तदावर्तस्य निष्पेषस्तथैव भगवत्सयोः धेनुकस्य स्वभ्रातु प्रलम्बस्य च संशयः गोपानां च परित्राणं दावाग्नेः परिसर्पतः दमनं कार्यस्याहेर्महाहेर्नन्दमोक्षणम् व्रतचर्या तु कन्यानां यत्र तुष्टो चुदो हृदैः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनं गोवर्धनोद्धारणं च शक्रस्य सुरभेरथा यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धैर्वधूरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः व्रतस्त्रीणां विलापश्च मथुरालोकनं ततः गजमुष्टिकचाणूर कंसादीनां च यो वधः मृदस्यानयनं सूनोः पुनस्सान्दीपने गुरोः मधुरायां निवसता यदुचक्रस्य यत्प्रियं कृतमुद्धव रामाभ्यागुतेन हरिराजिजाः जरासन्धसमानीत सैन्यस्य बहुशो वधः खादनं यमनेन्द्रस्य कुशस्थल्या निवेशनम् आदानं पारिजातस्य सुधर्माय सुनालयात् रुक्मिण्या हरणं युद्धे प्रमथ्य दिशतो हरेः हरस्य जृम्भणं